अभी हम काल भैरव भगवान का पूजन प्रारंभ करेंगे। आप लोग सावधान होकर श्रवण कीजिए। ये रक्षा हवन पूजन का स्टार्ट होगा। हरिओम तत्सत, हरिओम तत्सत, ओम विष्णु ओम विष्णु ओम विष्णु। अद्य पूर्व संग्रह सिद्धिरस्तु। विशेषतः भारत देश निवसत तथा च विविध देश विविध प्राञ्चाल विविध स्थान स्थित समस्त यजमानस्य कार्य साफल्यता प्राप्ति कामनार्थं, मन कामना परिपूर्णता प्राप्ति कामनार्थं, काल भैरव देवता प्रसन्न करणार्थम् इदं भैरव देवता पूजनं च अहं करिष्ये। ध्याये ध्यानम्। ॐ भैरवाय नमो नमः, काल भैरवाय नमो नमः। ॐ श्री काल भैरवाय नमो नमः। ॐ भावयत् च महादेवी चन्द्रकोटियुता प्रभा हिमकुन्देन्दु धवलां पञ्चवक्त्रां त्रिलोचनम् अष्टादश भुजैर्युक्तां सर्वानन्दकरोद्यताम्। ॐ श्री काल भैरवाय नमो नमः। ॐ श्री काल भैरवाय नमः। ध्याय ध्यानं समर्पयामि। अत्र इहागच्छ यतिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्त्रव सुप्रसन्नो सुप्रीतो वरदो भव। आवाहनं समर्पयामि। ॐ श्री काल भैरवाय नमः। आसनं समर्पयामि। ॐ श्री काल भैरवाय नमो नमः। ॐ अथ पादयो पाद्यजलं समर्पयामि। ॐ श्री काल भैरवाय नमः। हस्तयो अर्घजलं समर्पयामि। श्री काल भैरवाय नमः। मुखे आचमनीयं जलं समर्पयामि। अथ तीर्थादिजलं समर्पयामि। ॐ श्री काल भैरवाय नमो नमः। ॐ भो काल भैरव देवताभ्यो नमः। सुप्रसन्नो सुप्रीतो वरदो भव। ऐ भगवान् रुद्रो भैरव भैरवीपते, प्रसन्नो भव देवेश, नमस्तुभ्यं कृपानिधि। भूतेश्वर गणाधीक्षो भगवान् मुण्डमालिनः, आसनं दिव्यमीशान दास्येऽहं तुभ्यमीश्वरम्। ॐ भैरवाय नमः। ॐ श्री काल भैरवाय नमः। आसनं समर्पयामि। अथ पादयो पाद्यजलं समर्पयामि। ॐ श्री काल भैरवाय नमो नमः। ॐ रुद्रो बटुकभूतीशो भूतनाथ प्रजापति, पाद्यं गृहाण मद्दत्तं वीरबन्धो दयाकरः। ॐ श्रीकालभैरवाय नमः। पादयो पाद्यजलं समर्पयामि। काली स कालिका कान्त कालिकानन्दवर्धन, अर्घ्यं गृहाण देवेश साम्ब सर्वार्थदायकः। ॐ श्रीकालभैरवाय नमः। ॐ अथः घोरनादो घनश्यामो घनस्वामी घनान्तक, गृहाणाचमनीयं च पवित्रोदकं कल्पितम्। ॐ श्रीकालभैरवाय नमः। ॐ स्नानाय जलं मधुरं गोपय पुण्यं परपूतं पुरस्कृतं, स्नानार्थं देवदेवी स गृहाण परमेश्वरः। ॐ श्रीकालभैरवाय नमो नमः। दुर्लभ बन्दिविश्वा ददि सर्वं प्रियं परं तुष्टिदं भैरवीनाथ स्नानाय प्रतिगृह्यतां। घृतं गव्यं शुचिस्निग्धं सुसेव्यं पुष्टिदायकं, गृहाण कालिकानाथं स्नानाय चन्द्रशेखर। मधुरं मृदु मोहग्नं स्वाभङ्ग विनाशनं, महादेवे दुमुत्सृष्टं तव स्नानाय भैरवं। तप शान्तिकरारी शिरा मधुरास्वाद संयुता, स्नानार्थं देवदेवेश शर्करेयं प्रदीयते। ॐ श्री कालभैरवाय नमो नमः। गङ्गा गोदावरी रेवा पयोष्णी यमुना तथा सरस्वत्यादि स्नानार्थं प्रतिगृह्यताम्। ॐ श्रीकालभैरवाय नमः। तीर्थादिजलं च समर्पयामि। अथ विविध पुष्पं च निवेदयामि। सौवर्णरजतं ताम्रं कार्पासस्य तथैव च, उपवीत मया दत्तं प्रीत्यार्थं प्रतिगृह्यताम्। ॐ त्र्यम्बकं जमदग्नेः कश्यपस्य त्रायुगं, यदेवे त्रायुगं तन्नो अस्तु त्रायुगम्। ॐ श्रीकालभैरवाय नमो नमः। जीवान् तिलान् अक्षतान् च समर्पयामि। ॐ श्रीकालभैरवदेवताभ्यो नमो नमः। ॐ अथ पुष्पाणि च समर्पयामि। मल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो, मया नीतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ॐ श्रीकालभैरवाय नमो नमः। पुष्पमालां च निवेदयामि। विविधपुष्पं च समर्पयामि। ॐ श्रीकालभैरवाय नमो नमः। ॐ श्रीकालभैरवाय नमो नमः। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो, मया नीतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ॐ श्रीकालभैरवदेवताभ्यो नमो नमः। पुष्पमालां च समर्पयामि। अतः। भगवते श्री कालभैरवाय नमो नमः। नमस्कारं च पार्थिव पार्थ सम्भूत पार्थद प्रणत प्रभो पृथिवी स पृथातुन्द्र धरणी नायको नमः। पूजनः के विशेषतयानि कानि च पापानि जन्मान्तगतानि च तानि सर्वान् नश्यन्तु प्रदक्षिणा पदे पदे। ओम भैरव भगवान् पूजनं चकारयत्। ओम श्री कालभैरवाय नमो नमः। ओम श्री कालभैरवाय नमः। ओम श्री भैरव्यै नमः। ओम श्री मम महाभैरव्यै नमः। ओम सिंह सिंह भैरव्यै नमः। ओम धुम धूम्र भैरव्यै नमः। ओम भीम भीम भैरव्यै नमः। ओम उम उन्मत्त भैरव्यै नमः। ओम बम वशीकरण भैरव्यै नमः। ओम मोम मोहन भैरव्यै नमो नमः। भावयच्च महादेवीं चन्द्रकोटियुता प्रभां हिमकुन्द देन्दुधवलां पञ्चवक्त्रां त्रिलोचनाम् अष्टादशभुजैर्युक्तां सर्वानन्दकरोद्यमाम्। ओम श्रीं भैरव्यै नमः। श्री भैरवी पादुकां पूजयामि। ओम मम महाभैरव्यै नमः। महाभैरवी पादुकां पूजयामि। ओम सिंह सिंह भैरव्यै श्री सिंह भैरव्यै पादुकां पूजयामि। ओम धुम धूम्र भैरव्यै पूजयामि। ओम भीम भीम भैरव्यै पूजयामि। ओम ओम उन्मत्त भैरव्यै पूजयामि। ओम काम काल भैरव्यै पादुकां श्री पादुकां पूजयामि। ओम श्री काल भैरवाय नमो नमः। ओम बम वशीकरण भैरव्यै वशीकरण भैरवी पादुकां पूजयामि। ओम ओम मोहन भैरव्यै मोहन भैरवं पादुकां पूजयामि। ओम श्री भय काल भैरवाय नमः। सर्वांगम अंग अंग प्रत्यंगम पूजयामि। ओम श्री काल भैरवाय नमो नमः। ओम श्री भैरवनाथाय नमो नमः। ओम आधारशक्तये नमः। ओम प्रकृते नमः। ओम शेषाय नमः। ओम कूर्माय नमः। ओम पृथिव्यै नमः। ओम सुधाम्बुधये नमः। ओम मणिद्वीपाय नमः। ओम चिन्तामणि गुहाय नमः। ओम श्मशानाय नमः। ओम पारिजाताय नमः। ओम रत्नवेदिकाय नमः। ओम मणिपीठाय नमः। ओम मुनिभ्यो नमः। देवेभ्यो नमः। शिवेभ्यो नमः। ओम अथ सब मुण्डेभ्यो नमः। धर्माय नमः। ज्ञानाय नमः। वैराग्याय नमः। ऐश्वर्याय नमः। ज्ञानाय नमः। वैराग्याय नमः। अनैश्वर्याय नमः। ज्ञानात्मने नमः। इच्छाय नमः। ज्ञानाय नमः। क्रियाय नमः। कामिन्यै नमः। कामदायिन्यै नमः। रतिप्रियाय नमः। नन्दनाय नमः। ॐ मनोन्मनाय नमः। ऋषौ सदाशिव महाप्रीतपद्मासनाय नमः। गुरुभ्यो नमः। परमगुरुभ्यो नमः। परमेष्टिगुरुभ्यो नमः। विशेषतः देवेशि भक्तसुलभे परिवारसमन्विते यावत् त्वां पूजयिष्यामि तावत् त्वां सुस्थिरा भवः। विशेषतः एतद् कालभैरवदेवताभ्यो नमो नमः। ॐ श्री कालभैरवाय नमो नमः। ॐ श्री कालभैरवाय नमो नमः। ॐ अपवित्र पवित्र वा सर्वावस्थां वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तर शुचिः। ॐ श्री भैरवाय नमो नमः। ॐ श्री भैरवनाथाय नमः। सुप्रसन्नो सुप्रीतो वरदो भवः। ॐ भैरवनाथाय नमो नमः। अथ भैरव भगवान का प्रार्थना करिए और ये भैरव का कवच का पाठ हम करेंगे, आप लोग श्रवण करिए। सहस्रारे महाचक्रे कर्पूर धवले गुरुः पातु मां बटुको देवो भैरव सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेय्यां च रुरु पातु दक्षिणे चण्डभैरव। नैऋत्यां क्रोधन पातु उन्मत्तः पातु पश्चिमे। वायव्यं मां कपाली च नित्य पायात् सुरेश्वरः। भीषणो भैरव पातु उत्तरस्यां तु सर्वदा। संहार भैरव पायादीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभु। सद्यो जातस्तु मां पायात् सर्वतो से देवसेवितः, सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथास्तु। जले तत्पुरुष पातु स्थले ईशान एव च। डाकिन्या पुत्रक पातु पुत्रान् मे सर्वतः प्रभु। हाकिनी पुत्रक पातु दारांस्तु लाकिनी सुतः। पातु शाकिनिका पुत्र सैन्यं वै कालभैरवः। मालिनी पुत्रक पातु पशु नस्वान् गजांस्तथा। महाकालो वतु क्षेत्रं सेप। समीपं मे सर्वतो गिरः वाद्यं वाद्यप्रिय पातु भैरवो नित्यसम्पदः एतद् कवचमीशान तव स्नेहात् प्रकाशितं नारवेयं नरलोको लोकेषु सारभूतमुनिं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्योपकृपणेभ्यश्च शङ्करं यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न वै गिरै परिभूयते मन्त्रेण रक्षणे रक्षते योगी कवचं रक्षक यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भुजें रभां त्वचि पापी लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयत् पाठयद्वापि सम्पठिद्वापि नित्यश सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणः सततं पठयत यत्र यत्र भैरवसंस्थितिः न शक्नोति प्रभां वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय कालभैरवाय नमो नमः नमो बटुकभैरवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। ओम श्री काल भैरवाय नमः। कवचः सुशांतिरस्तु सत्याः सन्तु यजमानस्य कामाः। अभी हम काल भैरव का अष्टकम, जो काल भैरवाष्टकम है, उनका वाचन करेंगे। आप लोग रक्षा के लिए और सभी हमारे ग्रह गोचरीय प्रभाव का निवारण करे भैरव देवता और हमारे जितने भी शत्रु लोग हैं, वो सब नाश कर दीजिए और हमारे जीवन में सुख, शांति और समृद्धि का वर्षा कीजिए, ऐसा स्मरण करके ये काल भैरवाष्टम का पाठ हम करेंगे। आप लोग सभी शांत होकर इसका श्रवण कीजिए। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं कालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमन्नुजाक्षम् अक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमं विक्रमं प्रभुं विचित्रं ताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विणिक्वण मनोज्ञ हेम किङ्किणैलसत् कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकेतु धर्ममार्गनाशनं कर्मपाशमोचनं सुशमदायकं विभुं स्वर्णवर्णशेषपाश शोभिताङ्घ्रमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुका प्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदं समोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहास भिन्न पद्मजाण्डकोश संसति सन्तति दृष्टिपात नष्टयाय जालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं परातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोत्पपातापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। ॐ श्री कालभैरवाय नमो नमः। ध्याय ध्यानं च समर्पयामि। भो कालभैरव देवता, पूजितोऽसि, क्षमस्व। क्षमार्पणं च नमस्कारं च निवेदयामि।